पंचमुद्र सुलक्ष्य दर्शन भावमात्र निरूपणम् विद्युदादि दग्धगित्त रुचिर्वणोद विवर्धनम् चिन्मुकान्तरवर्तिनम् विलसद्विलासय मायुकम् प्रातरेव हि मानसात् भावये गुरुपादुका पञ्चवर्ण सुचिर्वचित्र विशुद्ध तत्व विचारणम् चंद्र सूर्य चिदग्नि मंडल मंडितम् घन चिन्मयम् चित्कला परिपूर्णमंतर चित्समाधि निरीक्षणम् प्रातरेव हि मानसान्तर्भावये गुरुपादुका हंसचारमकण्डनाद अनेकवर्णमरूपकम् शब्दजालमयं चराचर जन्तुदेहनिवासिनम् चक्रराजमनाहतोद्भवमेकवर्णमतत्परम् रात्रेव हि मानसान्तर्भावये गुरुपादुका जन्म कर्म विलीन कारण हेतुभूतमभूतकम् जन्म कर्म निवारकम् शुचिपूरकम् भवतारकम् नामरूप विवर्जितम् निजनायकम् शुभदायकम् प्रातरेव हि मानसान्तर्भावये गुरुपादुका तप्त काञ्चन दीप्यमान महानुमात्रमरूपकम् चन्द्रकान्तर तारकैरवमुज्ज्वलम् परमास्पदम् मेलनीरदमध्यमस्थित विद्युदादि विभाषितम् प्रातरेव हि मानसान्तर्भावये गुरुपादुका स्थूल सूक्ष्म सकारणान्तर केलनम् परिपालनम् विश्वतैजस प्राङ्गचेतसमन्तरात्म निजांशुकम् सर्वकारणमीश्वरम् निटलान्तराल विहारकम् प्रातरेव हि मानसान्तर्भावये गुरुपादुकाम् प्रातरेव हि मानसान्तर्भावये गुरुपादुकाम् इति श्रीमच्छङ्कर भगवत्पादाचार्य विरचितः श्री सद्गुरु पादुकस्तवः। నమస్కారం అండి, నా పేరు జయలక్ష్మి. మా గురువు గారు భద్రం శారదాదేవి గారు TV5 వారు నాకు ఈ అవకాశాన్ని ఇచ్చినందుకు ధన్యవాదాలు. సాన భట్టి నమోగి న్యాయ
Yeah.